जय गुरुदत्ता ॐ श्रीगणेशाय नमः दत्तात्रीया तव शरणं दत्तनाता तव शरणं त्रिगुणात्मकत्रिगुणातीतं त्रिभुवनपालक तव शरणं शाश्वतमूर्ते तव शरणं श्यामसुन्दरा तव शरणम् शेषाभर्णा शेषभूषण शेषगुरु तव शरणम् षड्भुजमूर्ते तव शरणं षड्भुजयति वर तव शरणं दण्डकमण्डलु गदा शङ्खचक्रधर तव शरणम् करुणानिदे तव शरणं करुणसागरात् तव शरणं श्रीपादश्रीवल्लभगुरुवर श्रीनुसिंहसरस्वति तव शरणं श्रीगुरुनाथ तव शरणं सद्गुरुनाथ तव शरणं कृष्णासङ्गमतुरुवरवासि भक्तवत्सला तव शरणम् कृपामूर्ते तव शरणं कृपासागरात् तव शरणं कृपा कटाक्षा कृपावलोकन् कृपानिधे प्रभु तव शरणं कालान्तक तव शरणं कालनाशनात् तव शरणं पूर्णानन्दा पूर्णपरेशा पुराणपुरुषा तव शरणम् जगदीशा तव शरणं जगन्नादा तव शरणम् जगत्पालका जगदादीशा जगदुद्धारा तव शरणम् अखिलान्तरा तव शरणम् अखिलैश्वर्या तव शरणं भक्तप्रियावज्रपञ्जरा प्रसन्नवक्त्रा तव शरणम् दिगम्बरा तव शरणं दीनदयागन तव शरणं दीनानाता दीनदयालु दीनोद्धारा तव शरणं तपोमूते तव शरणं तेजोरासे तव शरणं ब्रह्मानन्दा ब्रह्मसनातन ब्रह्ममोहना तव शरणम् विश्वात्मका तव शरणं विश्वरक्षका तव शरणम् विश्वम्बरा विश्वजीवन विश्वपरात्पर तव शरणम् विघ्न अन्तका तव शरणं विघ्ननाशका तव प्राणवातीता प्रेमवर्दन प्रकाशमूते तव शरणम् निजानन्दा तव शरणं निजपददायक तव शरणं नित्यनिरञ्जननिराकार निराधारा तव शरणम् चिद्घनमूर्ते तव शरणं चिदाकारा तव चिदात्मरूपा चिदानन्द चित्सुकन्दा तव शरणम् अनादिमूर्ते तव शरणम् अखिलावतारा तव शरणम् अनन्तकोटिब्रह्माण्डनायक अघटितघटना तव शरणम् भक्तोद्धारा तव शरणं भक्तरक्षका तव शरणम् भक्तानुग्रहा भक्तजनप्रियपतितोद्धारा तव शरणम्